आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यम् न हि प्रजानामि तव प्रवृत्तिम् आख्याहि मे को भवान् उग्ररूपो नमः अस्तु ते देववर प्रसीद विज्ञातुम् इच्छामि भवन्तम् आद्यम् नहि प्रजानामि तव प्रवृत्तिम् आख्याहि मे को भवानुग्ररूपो ख्याविमेको भवानुग्ररूपो नमोस्तु ते देववरप्रसीद नमोस्तु ते देववरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यम् विज्ञातुमिच्छामि भवन्तमाद्यं नहि प्रजानामि तव प्रवृत्तिम् नहि प्रजानामि ख्याहिमेको भवानुग्ररूपो नमोऽस्तु ते देवभरप्रसीद आख्याहिमेको भवानुग्ररूपो नमोऽस्तु ते देवभरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यन्न हि प्रजानामि तव प्रवृत्तिम् आख्याहि भवानुग्ररूपो नमोऽस्तु ते देवभरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् विज्ञातुमिच्छामि भवन्तः आद्यं हि प्रजानामि